జై శ్రీమన్నారాయణ. 10వ దశకం. వైకుంఠవర్ధితబలోదభవత్ప్రసాదా అంబోజయోనిరసృజత్ కిల జీవదేహాన్ స్థానూని భూరుహమయాని తదా తిరశ్చాం జాతిర్మనుష్యనివహానపి దేవభేదాన్ మిథ్యాగ్రహస్మి మతిరాగవికోపభీతిః అజ్ఞానవృత్తిమితి పంచవిధాం ససృష్ట్వా ఉద్దామతామసపదార్థవిధానదూనః తేనే త్వదీయచరణం స్మరణం విశుద్ధ్యై తావత్ ససజ్జమనసా సనకం సనందం భూయః సనాతనమునిం చ సనత్కుమారం ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवानीम् तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्या भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च हा विरिञ्चेत्यादो किल तेन सरुद्रनामाम् एकादशाह्वयतया च विभिन्नरूपं रुद्रं विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणिन्नः प्राह प्रजाविरचनाय च सादरं तं रुद्राभिसृष्टभयदाकृतिरुद्रसङ्गा सम्पूर्यमाना भुवनत्रयभीतचेताः मामा प्रजा सृजतपश्चरमङ्गलाये त्याचष्टतं कमलभूर्भवतीरितात्मा तस्यादसर्गरसिकः समरीचिरत्रिः तत्राङ्गिराक्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षो श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नदकर्दमञ्च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणानि वहानपि सर्वविद्याः कुर्वन् निजाननगणा चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् आप्राप्नुवं स्तव पदाम्बुजमाश्रितोऽभूत् जानस्नुपाया मददेहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयस्त्वं गोविन्द मारुतपुरे स निरुन्दिरोगान्